इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः दिव्यानन्द झाः आदौ मुख्य वार्ताः प्रधानमन्त्री नरेन्द्र मोदी कोरोना महामारी संघर्षे द्रुतगत्या परीक्षणस्य आवश्यकतां सविशेषं समुदीरितवान् देशे अधुनावधि चतुश्चत्वारिंशत् लक्षाधिक अष्टादश कोटितः अपि अधिकाः जनाः कोविड ऊनविंशति प्रतिरोधि सूच्यौषधं प्राप्तवन्तः। देशे कोविड ऊनविंशति संक्रमण प्रकरणेषु तज्जन्य मृत्युमितौ च शनैः शनैः अपचितिः भवति। गतासु चतुर्विंशति होरासु देशे त्रिषष्टि सहस्राधिक द्विलक्षमितानि नूतनानि कोरोना प्रकरणानि पुष्टीकृतानि। सम्प्रति कोविड रोगिणां स्वस्थतामिति प्रतिशतं 85.6% जाता। असम प्रशासनेन शुक्रवासरात् अन्तर्जनपदं गमनागमने प्रतिबन्ध प्रवर्तनाय घोषणा कृता। तावता क्षीण प्रचण्ड झंझावातेन क्षति। साहाय्योद्धार कार्ये संलग्ना भारतीय नौसेना। उत्तराखण्डे बद्रीनाथ मन्दिरस्य कपाटम् अद्य प्रातः पारम्परिक रीत्या आस्था भावनया च समुद्घाटितम्। अपि च संयुक्त राष्ट्रेण अमेरिकया ब्रिटेनेन च इस्राइल फलिस्तीनयोः भीषण संघर्षम् अभिलक्ष्य तत्रत्यानां नागरिकाणां सुरक्षायै समाहूतम्। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्य भावनया युध्यति। भवन्तः अपि यथायोग्यं सूच्यौषधं स्वीकृत्य अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी देशे कोरोना महामार्याः उन्मूलनाय द्रतगत्या परीक्षणस्य आवश्यकतां प्रतिपादितवान्। अत्रान्तरे कोरोना दुष्प्रभावितानां शून्य सम्पर्के अवस्थानाय स्थानीय स्तरे स्थल निर्माणस्य अपि आवश्यकता तेन सविशेषम् उक्ता। प्रधानमन्त्री अवदत् यत् यावत् शीघ्रं जनाः विषाणोः विषये सविस्तरं बोधयिष्यन्ति, तावत् शीघ्रमेव एतस्य उन्मूलनं सम्भवम् अस्ति। प्रधानमन्त्री अद्य राज्यानां जनपदानां च क्षेत्राधिकारिभिः समं अन्तर्जालाधृतं संवादं करोति स्म। श्रीमता मोदिना उक्तं यत् स्वयं महामारी पीडिताः अपि अनेके अधिकारिणः जनसेवामार्गं नैव अत्यजन्। प्रधानमन्त्रिणा जनपदाधिकारिणः प्रोक्ताः यत् ते महामारीं परास्तुं स्वीयान् अभिनव विचारान् प्रकटयन्तु, येन संक्रमणस्य निरोधनाय निर्मितायां योजनायां तेषां विचाराणां समावेशः भवेत्। प्रधानमन्त्री उक्तवान् यत् क्षेत्राधिकारिणां कार्यम् अग्रिम पंक्तोरतानां कर्मिणां मनोबलवर्धनम् अस्ति। औषधानां चिकित्सा उपकरणानां च कार्ये अविध व्यापारः न कथमपि सहिष्यते। सममेव जनपदाधिकारिणः आश्वस्ताः यत् संक्रमणस्य रोधनाय केन्द्रं तेभ्यः सर्वविधं साहाय्यम् उपपादयिष्यति। अवधेयं यत् प्रधानमन्त्रिणा समं साधिते संवादे अधिकारिभिः स्वीयाः श्रेष्ठाः अनुभवाः प्रकाशिताः। ग्रामेषु अपि संक्रमणस्य नियमनाय परामर्शाः प्रदत्ताः। अत्र संवादे केन्द्रीय गृहमन्त्रिणं स्वास्थ्यमन्त्रिणं च समेत्य अनेकेषां राज्यानां मुख्यमन्त्रिणः सहभागं कृतवन्तः। देशे कोविड ऊनविंशति संक्रमण प्रकरणेषु तज्जन्य मृत्युमितौ च शनैः शनैः अपचितिः भवति। परन्तु अधुना अपि कतिपयेषु राज्येषु केन्द्रशासित प्रदेशेषु च संक्रमणस्थितिः गम्भीरा सूच्यते। स्वास्थ्य परिवार कल्याण मन्त्रालयस्य अनुसारि गतासु चतुर्विंशति होरासु प्रायः द्वाविंशति सहस्राधिक चतुर्लक्ष संख्याकाः कोरोना रोगिणः स्वस्थीभूताः। इत्थं सम्प्रति स्वस्थतामिति प्रतिशतं 85.6% जाता अस्ति। देशे अधुनावधि आहत्य 15.2 लक्षाधिक अपि अधिकाः जनाः स्वस्थीभूताः। मन्त्रालयेन उक्तं यत् इदानीं यावत् 53.3 लक्षमिताः कोरोनया संक्रमिताः जनाः सम्प्रति देशे विभिन्नेषु चिकित्सालयेषु उपचर्यन्ते। गतदिने देशे 63,000+ नूतनानि कोरोना प्रकरणानि पुष्टीकृतानि। स्वास्थ्यमन्त्रालयेन सूचितं यत् गतासु चतुर्विंशति होरासु 29,300+ जनाः अस्मात् संक्रमणात् मृत्युम् उपगताः। इत्थं देशे मृतकानां संख्या वर्धित्वा 78,000+ अपि अधिका जाता।
भारतीय आयुर्विज्ञान अनुसंधान परिषद सूचितवती यत् गतदिने प्रायः 79,000+ अष्टाधिकलक्षमितानि कोविड परीक्षणानि जातानि। इत्थं देशे अधुनावधि 82,00,031 कोटिमितानि कोविड परीक्षणानि जातानि। ध्यानास्पदम् अस्ति यत् देशे सम्प्रति 42,00,500+2,000 संख्याकेष् केन्द्रेष् कोविड परीक्षणानि भवन्ति। अत्र 25,00,200 केन्द्राणि शासकीयानि, अन्यानि 90,00,200 केन्द्राणि च शासकीयेतराणि सन्ति। अत्रान्तरे देशे अधुनावधि 44,00,018 कोटित अपि अधिका जना कोविड 19 प्रतिरोधि सूच्यौषधं प्राप्तवन्त। स्वास्थ्य परिवार कल्याण मन्त्रालयस्य अधिकारिणा सूचितं यत् गतास् 24 होरास् 10,00,015,000 मितेभ्य लाभार्थिभ्य कोविड 19 प्रतिरोधि सूच्यौषधं प्रदत्तम्। ध्यानास्पदम् अस्ति यत् कोविड सूच्यौषध अभियानस्य तृतीयं चरणं अस्य मासस्य प्रथम दिनांकात् आरब्धम्। एतद् अभियानान्तर्गतं 18-44 वयोवर्गीयेभ्य जनेभ्य इदं सूच्यौषधं दीयते। असमे समेधमानानि कोरोना प्रकरणानि दृष्ट्वा प्रशासनं जनपदस्तरीये गमनागमने प्रतिबन्धं प्रवर्तयिष्यते इति निर्णयं विहितवत्। रोधादेशस्य अनुपालनं शुक्रवासरात् भविष्यति। एतद्विषयिणी घोषणा गतदिने राज्य आपत् प्रबन्धन प्राधिकरणेन कृतासीत्। तत्र 50 आयुवर्गात् वरिष्ठानां संक्रमण पीडितानां अन्य रोगाक्रान्तानां च कृते स्वास्थ्य विभागेन गृहे अवस्थानं निषिद्धम् अस्ति। तेन संस्थागते सम्पर्क शून्ये भवने अवस्थातुं परामृष्टाः सन्ति। स्वास्थ्य विभागेन कथितं यत् 7 दिनानि यावत् रोगाक्रान्तानां उपचारः स्थानीये पृथगावासे भविष्यति, अनन्तरं च ते गृहं गत्वापि 7-दिनात्मकं पृथगावासं परिपालयिष्यन्ति। संस्कृतवार्ताः इदानीम् आकाशवाणीतः प्रसार्यन्ते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च newsonair इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। भारतीय नौसेना ताउते इति प्रचण्ड झंझावातेन दुष्प्रभावितेष् क्षेत्रेष् अनारतं साहाय्योद्धार कार्यं समाचरति। सेनायाः 6-दलात्मकः समूहः दिवे साहाय्य कार्ये संलग्नः अस्ति। 12-होरात्मिकां यात्रां विधाय दलमिदं दुष्प्रभावितं स्थलं सम्प्राप्तमस्ति। साम्प्रतं यावत् सेनासमूहेन मार्गेष् पतिताः वृक्षाः अपाकृताः, अपि च प्रचण्डेन वायुवेगेन उत्खनिताः विद्युत्स्तम्भाः अपि अपसारिताः। अपरत्र सेनासमूहः तत्र दीवे कोरोना संक्रमणात् दुष्प्रभावितेभ्यः जनेभ्यः आवश्यक चिकित्सा सामग्रीः प्रापयति, निर्बाधं गमनागमनाय अपि साहाय्यं करोति। साम्प्रतं स्थानीय जनानां क्षतिपूर्तये अपि प्रशासनस्य सहायतां कुर्वन्ति सेनायाः दलानि। यद्यपि इदानीं वायुवेगः मन्दः सूच्यते, झंझावातेन दुष्प्रभावितेष् बोटाड अमरेली भावनगरेष् सेनायाः अतिरिक्त 6 समूहाः जूनागढं प्रेषिताः सन्ति। एतदतिरिच्य भारतीय नौसेना साहाय्य कार्ये लग्ना अस्ति। भारतीय नौसेना द्वारा साम्प्रतं यावत् P-50-300 नामक नौकातः 77-100 कर्मचारिणः परित्राताः। विभिन्न स्थानेष् अधुना अपि सेना परित्राण कार्यं प्रचालयति। केन्द्रीय गृहमन्त्री अमितशाहः चक्रवातेन दुष्प्रभावितानां राज्यानां स्थितिं समीक्षितवान्। अत्र देशे गृहमन्त्रिणा राजस्थान महाराष्ट्र गुजरात राज्यानां दादरा नगर हवेली इत्यस्य केन्द्रशासित प्रदेशस्य शासकैः च समं संवादः साधितः। असौ उक्तवान् यत् दुष्प्रभावितानां राज्यानां सर्वसम्भवं साहाय्यम् उपलम्भयिष्यति केन्द्रम्। उत्तराखण्डे बद्रीनाथ मन्दिरस्य कपाटम् अद्य प्रातः पारम्परिक रीत्या आस्थाभावनया च समुद्घाटितम्। शीतकालिकम् अवकाशानन्तरं वैदिकमन्त्रोच्चारपूर्वकं विविध धार्मिक अनुष्ठानपूर्वकं मन्दिरे पूजा सम्पन्ना। अत्रावसरे मन्दिरं विशेषरूपेण सुसज्जितम् आसीत्। कोविड 19 महामारी कारणात् अत्रावसरे मन्दिरे पण्डिताः जनपद प्रशासनस्य कतिपयाः वरिष्ठाः अधिकारिणः च एव उपस्थिताः आसन्। संयुक्तराष्ट्रेण अमेरिकया ब्रिटेनेन च इस्राइल फलिस्तीनयोः भीषण संघर्षम् अभिलक्ष्य तत्रत्यानां नागरिकाणां सुरक्षायै समाहूतमस्ति।